CIET NCERT द्वारा प्रस्तुतम् अस्ति अष्टकक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। सप्तमः पाठः मञ्जुलमञ्जूषा सुन्दरसुरभाषा। पृष्ठस्य दक्षिणतः एकं स्केनर् अस्ति। एतस्य पाठस्य अधिकाधिकं ज्ञानाय स्केन् कर्तुं शक्नुवन्ति। पृष्ठसङ्ख्या 75। पृष्ठे 4 चित्राणि सन्ति। अत्र द्वे बालिके संस्कृतदिवसस्य विषये वार्तालापं कुरुतः। प्रथमा वदति, भगिनी, अद्य श्रावणी पूर्णिमा अस्ति, वदतु एतस्याः किं वैशिष्ट्यम्? पुनः अपरा वदति, अहं जानामि, अद्य संस्कृतदिवसः अस्ति, वयम् एतम् आसप्ताहम् आचरामः। पुनः प्रथमा वदति, अहो, एवं, किं तत्र भवती भागं ग्रहीष्यति? पुनः अपरा वदति, आम्, ओमिति, अहं तु गीतगायनप्रतियोगितायां भागं ग्रहीष्यामि। पुनः प्रथमा वदति, भगिनी, अहमपि आगन्तुम् इच्छामि। अपरा पुनः वदति, अवश्यम्, अहं भवत्याः कृते अधुना एव निमन्त्रणं पत्रं यच्छामि। पुनः प्रथमा पुनः वदति, सत्यं, किं भवत्याः विद्यालये संस्कृतदिवसम् अधिकृत्य केषाञ्चन विशिष्टकार्यक्रमाणां योजना कृता? पुनः अपरा वदति, आम्, ओमिते, मम विद्यालये अनेकेषां कार्यक्रमाणां योजना रचिता। पुनः प्रथमा वदति, भगिनी, तत्र भवती किं गीतं गास्यति? कृपया मामपि श्रावयतु। अस्तु। अपरा वदति, अस्तु, अहं गायामि, भवती अनुगायतु। मुनिवर विकसित कविवर विलसित मञ्जुल मञ्जूषा सुन्दर सुरभाषा अयि मातस्तव पोषण क्षमता मम वचनातीता सुन्दर सुरभाषा। पृष्ठसङ्ख्या 76। पदच्छेदः। मुनिवर विकसित कविवर विलसित मञ्जुल मञ्जूषा सुन्दर सुरभाषा अयि मातः तव पोषणक्षमता मम वचनातीता सुन्दर सुरभाषा। अन्वयः। त्वं मुनिवर विकसित कविवर विलसित मञ्जुल मञ्जूषा सुन्दर सुरभाषा असि। अयि मातः तव पोषणक्षमता मम वचनातीता अस्ति। भावार्थः। संस्कृतभाषा अतीव सुन्दरभाषा, देवभाषारूपेण च परिचिता अस्ति। मुनयः अस्याः संस्कृतभाषायाः विकासं कृतवन्तः। एषा भाषा भूयिष्ठानां भारतीयभाषाणां तथा विश्वस्य बहूनां भाषाणां च जननी भाषा, कोष्ठके स्रोतभाषा, गुरुभाषा, कोष्ठके पुनः पूरकभाषा वा अस्ति। बहवः कवयः काव्यरचनया अस्याः सौन्दर्यं वर्धितवन्तः। कोमलपदावल्या परिपूर्णा एषा ज्ञानपेटिका अस्ति। संस्कृतभाषा स्वपदावलिभिः अन्याः भाषाः ज्ञानं विज्ञानं च परिपोषयति। संस्कृतभाषायाः गौरवं वर्णनातीतम् अस्ति। अस्मिन् पृष्ठे भारतस्य 4 श्रेष्ठमहानकवयः सन्ति। उपरि वामभागे महाकवि आदिकवि च वाल्मीकिः अस्ति। दक्षिणभागे कालिदासः अस्ति। पुनः अधः वामभागे वेदव्यासकविः अस्ति। अनन्तरं दक्षिणभागे महाकवि वाणः अस्ति। अस्तु, पठामः। वेदव्यास वाल्मीकिमुनीनां कालिदास वाणादिकवीनां पौराणिक सामान्यजनानां जीवनस्य आशा। सुन्दर सुरभाषा, सुन्दर सुरभाषा। पदच्छेदः। वेदव्यास वाल्मीकि मुनीनां कालिदास वाणादिकवीनां पौराणिक सामान्यजनानां जीवनस्य आशा सुन्दर सुरभाषा। अन्वयः। कोष्ठके त्वं वेदव्यास वाल्मीकि मुनीनां कालिदास वाणादिकवीनां पौराणिक सामान्यजनानां जीवनस्य आशा कोष्ठके असि त्वं सुरभाषा पुनः कोष्ठके असि। भावार्थः। संस्कृतभाषा अतिरमणीया भाषा अस्ति। वाल्मीकि वेदव्यासः इत्यादयः मुनयः रामायण महाभारत पुराणादीनां ग्रन्थान् रचितवन्तः। कालिदास बाणभट्टप्रभृतयः विशिष्टाः कवयः अपि उपादेयानि काव्यानि रचितवन्तः। प्राचीनकालाद् आरभ्य इदानीं यावत् सामान्यजनानां जीवनं संस्कृतभाषाया रचितैः काव्यैः प्रभावितम् अस्ति। संस्कृतभाषा बहूनां लक्षाणां प्रापिका अस्ति। अतः संस्कृतभाषा सुरभाषा अस्ति। पृष्ठसङ्ख्या 78। अत्र चित्रे पुरातत्त्वविशिष्टं किमपि भवनम् अस्ति। श्रुतिसुखनिनदे सकलप्रमोदे स्मृतिहितवरदे सरस विनोदे गतिमति प्रेरक काव्यविशारदे तव संस्कृतिरेषा सुन्दर सुरभाषा, सुन्दर सुरभाषा। पदच्छेदः। श्रुतिसुखनिनदे सकलप्रमोदे स्मृतिहितवरदे सरस विनोदे गतिमति प्रेरक काव्यविशारदे तव संस्कृतिः एषा सुन्दर सुरभाषा। अन्वयः। हे श्रुतिसुखनिनदे सकलप्रमोदे स्मृतिहितवरदे सरसविनोदे गतिमति प्रेरक काव्यविशारदे तव एषा संस्कृतिः कोष्ठके अस्ति पुनः कोष्ठके त्वं सुन्दर सुरभाषा कोष्ठके असि। भावार्थः। वस्तुतः रमणीयाः देवत्वविधायिनी संस्कृतभाषा संस्कृतेः जननी सदृशी अस्ति। संस्कृतभाषायाः ध्वनिश्रवणेन सुखं वर्धते, सर्वे जनाः आनन्दिताः भवन्ति। संस्कृतभाषा वररूपेण संस्कारजन्यं ज्ञानं प्रयच्छति, सरसं विनोदभावं च प्रकाशयति, मानवजीवने उत्तमां गतिं बुद्धिं च प्रददाति। काव्यशास्त्रपरिपूर्णा संस्कृतभाषा अस्माकं संस्कृतिं रक्षति प्रसारयति च। पृष्ठे अधः पुरातत्त्वविशिष्टं किमपि स्थापत्यमस्ति। पृष्ठसङ्ख्या 79। नवरसरुचिरालङ्कृतिधारा वेदविषय वेदान्तविचारा वैद्य व्योम शास्त्रादिविहारा विजयते धारायां सुन्दर सुरभाषा, सुन्दर सुरभाषा। पदच्छेदः। नवरसरुचिरा अलङ्कृतिधारा वेद विषय वेदान्त विचारा वैद्य व्योम शास्त्रादि विहारा विजयते धरायां सुन्दर सुरभाषा। अन्वयः। नवरसरुचिरा अलङ्कृतिधारा वेद विषय वेदान्त विचारा वैद्य व्योम शास्त्रादि विहारा धरायां सुन्दर सुरभाषा विजयते। भावार्थः संस्कृतकाव्यशास्त्रेषु शृङ्गार, हास्य, करुण, रौद्र, वीर, भयानक, विभत्स, अद्भुत, शान्तप्रभृतयः नवसंख्यकाः रुचिराः रसाः सन्ति। शब्दार्थपूर्णाः विविधाः। अलङ्काराः शोभन्ते। वेद, उपनिषत्, वेदान्त, पुराणादीनां विचाराः जनान् अभिप्रेरयन्ति। चिकित्साविज्ञान खगोलशास्त्रादिभिः सह संस्कृतभाषा पृथिव्यां विहरति। एवं संस्कृतभाषा सर्वत्र विजयते। पृष्ठसङ्ख्या 79। अत्र अधः एका सारणी अस्ति। अत्र लिखितमस्ति वयं शब्दार्थान् जानीमः। अत्र पञ्चकोष्ठाः सन्ति। प्रथमे शब्दः, द्वितीये अर्थः, तृतीये हिन्दी, चतुर्थे इंग्लिश, पञ्चमे मातृभाषया अर्थं लिखत। अत्र स्वभाषायाम् अर्थं लिखितव्यं भवति। पुनः मातृभाषायां किं भवति लिखन्तु। विकसिता, तस्य अर्थः विस्तारिता। हिन्द्यां विकसित की गई, आङ्ग्ले प्रोग्रेसिव्ली डेवलप्ड्। अत्र मातृभाषायां किं भवति लिखन्तु। पुनः विलसिता, तस्य अर्थः रञ्जिता। हिन्द्यां आनंद देने वाली, आङ्ग्ले that which gives Joy. मातृभाषायां किं भवति लिखन्तु। शब्दः मञ्जुला, अर्थः मनोहरा। पुनः मञ्जुला, अर्थः मनोहरा। हिन्द्यां मन को हरने वाली, आङ्ग्ले लवली चार्मिंग। मातृभाषायाम् अर्थः किं भवति लिखन्तु। पुनः मञ्जूषा, पेटिका, पेटी, बॉक्स, इन्केश्मेण्ट्। मातृभाषायां किं भवति लिखन्तु। पुनः पोषणक्षमता, अर्थः पालनशक्तिः। हिन्द्यां पोषण की क्षमता, आङ्ग्ले नर्टिंग कैपेसिटी। मातृभाषायाम् अर्थः किं भवति लिखन्तु। शब्दः मे, अर्थः मम। हिन्द्यां मेरे, आङ्ग्ले माइन्। मातृभाषायां किं भवति लिखन्तु। शब्दः अतीता, अर्थः अतिक्रान्ता। हिन्द्यां पार हो, आङ्ग्ले बेयोण्ड्। मातृभाषायां किं भवति लिखन्तु। स्वमातृभाषायां किं भवति लिखन्तु। शब्दः वृन्दानाम्, अर्थः समूहानां। हिन्द्यां समूहों की, आङ्ग्ले ऑफ ग्रुप्स्। स्वमातृभाषायां किं भवन्ति लिखन्तु। शब्दः नवम्, अर्थः नूतनं। हिन्द्यां नई, आङ्ग्ले न्यू। स्वमातृभाषायां किं भवति लिखन्तु। शब्दः वचनातीता, अर्थः वर्णनातीता। हिन्द्यां वाणी से परे, आङ्ग्ले बियॉन्ड वर्ड्स्। स्वमातृभाषायां किं भवति लिखन्तु। शब्दः भूयिष्ठानां, शब्दः भूयिष्ठानां, अर्थः अधिकतराणां। हिन्द्यां अधिकांश, आङ्ग्ले मोस्ट्ली। स्वमातृभाषायां किं भवति लिखन्तु। पृष्ठसङ्ख्या 80। पुनः एका सारणी अस्ति। अत्र पञ्चकोष्ठाः सन्ति। प्रथमे शब्दः, द्वितीये अर्थः, तृतीये हिन्दी, चतुर्थे इंग्लिश, पञ्चमे मातृभाषया अर्थं लिखत। शब्दः श्रुतिसुखनिनदे, अर्थः श्रवणसुखध्वनिदात्री। हिन्द्यां कर्णप्रिय ध्वनि देने वाली, आंग्ले sound of which is pleasant to listen. मातृभाषायाम् अर्थः किं भवति लिखन्तु। शब्दः सकलप्रमोदे, अर्थः सर्वेभ्यः आनंदमयी। हिन्द्यां सभी को आनंद देने वाले, आंग्ले that which gives pleasure to all. मातृभाषायां किं भवति लिखन्तु। शब्दः सरसविनोदे, अर्थः सरसविनोदशीले। हिन्द्यां मधुर विनोद करने वाली, आंग्ले that which creates pleasant humour. स्वमातृभाषायां किं भवति लिखन्तु। शब्दः काव्यविशारदे, अर्थः काव्य पारंगते। हिन्द्यां काव्य करने में पारंगत। आंग्ले ओह प्रोफिसिएंट इन लिटरेचर। स्वमातृभाषायां किं भवति? लिखन्तु। शब्दः रुचिरा, अर्थः रुचिकरा। हिन्द्यां आनंद प्रदान करने वाले। आंग्ले that which gives happiness. मातृभाषायां कः अर्थः भवति? लिखन्तु। शब्दः अलंकृतिधारा, अर्थः अलंकाराणाम् आधात्री। हिन्द्यां अलंकारों को धारण करने वाले। आंग्ले वेल ऑर्नामेंटेड। स्वमातृभाषायां किं भवति? लिखन्तु। शब्दः व्योमशास्त्रम्, अर्थः अंतरिक्षशास्त्रम्। हिन्द्यां अंतरिक्षविज्ञानम्। आंग्ले एस्ट्रोनॉमी। स्वमातृभाषायां किं भवति? लिखन्तु। शब्दः धरायाम्, अर्थः पृथिव्यां। हिन्द्यां धरती पर। आंग्ले ऑन अर्थ। स्वमातृभाषायां किं भवति? लिखन्तु। अत्र इदम् अवधेयम्। परस्परसम्बन्धानां सार्थकपदानाम् एकपदीभावः समासः इति कथ्यते। प्रायेण द्वयोः ततोधिकानां वा पदानां संक्षिप्तीकरणं नाम समासः। यथा नद्याः तीरं नदीतीरं, राज्ञः पुत्रः राजपुत्रः, सुराणां भाषा सुरभाषा, पोषणस्य क्षमता पोषणक्षमता, वचनम् अतीता वचनातीता, नवसंख्याकाः रसाः नवरसाः, नवरसैः रुचिरा नवरसरुचिरा। समासानां विविधाः प्रभेदाः सन्ति। अव्ययीभावः, तत्पुरुषः, कर्मधारयः, द्विगुः, द्वन्द्वः, बहुव्रीहिः च इति। अव्ययीभावसमासे प्रायः पूर्वम् अव्ययपदस्य प्रयोगः भवति। यथा रूपस्य योग्यम् अनुरूपम्। तत्पुरुषसमासे परपदस्य प्राधान्यं भवति। यथा सुराणां भाषा सुरभाषा। द्विगुसमासे पूर्वं संख्यावाचकपदस्य व्यवहारः भवति। यथा पञ्चानां वटानां समाहारः पञ्चवटी। बहुव्रीहिसमासे अन्यपदस्य प्राधान्यं भवति। यथा पीतम् अम्बरं यस्य सः पीताम्बरः। कोष्ठके श्रीविष्णुः। पृष्ठसंख्या 81। अभ्यासात् जायते सिद्धिः। प्रथमः, अधः प्रदत्तानां प्रश्नानाम् एकपदेन उत्तरं लिखत। क. सुन्दर सुरभाषा कस्य वचनातीता? रिक्तस्थानं पूरयतु। ख. संस्कृतभाषा कुत्र विजयते? रिक्तस्थानं पूरयतु। ग. संस्कृतभाषा कस्य आशा? रिक्तस्थानं पूरयतु। घ. संस्कृते कति रसाः सन्ति? रिक्तस्थानं पूरयतु। ङ. कस्याः ध्वनिश्रवणेन सुखं वर्धते? रिक्तस्थानं पूरयतु। द्वितीयः प्रश्नः, अधः प्रदत्तानां प्रश्नानां पूर्णवाक्येन उत्तरं लिखत। क. संस्कृतभाषा केषां जीवनस्य आशा अस्ति? रिक्तस्थानं पूरयतु। ख. केषां विचाराः जनान् अभिप्रेरयन्ति? रिक्तस्थानं पूरयतु। ग. कैः रसैः समृद्धा साहित्यपरम्परा विराजते? रिक्तस्थानं पूरयतु। घ. संस्कृतभाषा केषु शास्त्रेषु विहरति? रिक्तस्थानं पूरयतु। ङ्. संस्कृतभाषायाः कानि कानि सम्बोधनपदानि अत्र प्रयुक्तानि? रिक्तस्थानं पूरयतु। तृतीयः प्रश्नः, रेखाङ्कितपदानि आश्रित्य प्रश्ननिर्माणं कुरुत। मुनिगणाः संस्कृतभाषायाः विकासं कृतवन्तः। अत्र रेखाङ्कितपदमस्ति संस्कृतभाषायाः। रिक्तस्थानं पूरयतु। ख. सामान्यजनानां जीवनं काव्यैः प्रभावितम् अस्ति। अत्र रेखाङ्कितपदमस्ति काव्यैः। रिक्तस्थानं पूरयतु। ग. कवयः अपि उपादेयानि काव्यानि रचितवन्तः। अत्र रेखाङ्कितपदमस्ति उपादेयानि। रिक्तस्थानं पूरयतु। घ. संस्कृतभाषा पृथिव्यां विहरति। अत्र रेखाङ्कितपदमस्ति पृथिव्यां। रिक्तस्थानं पूरयतु। ङ्. संस्कृतभाषा विविधभाषाः परिपोषयति। अत्र रेखाङ्कितपदमस्ति विविधभाषाः। रिक्तस्थानं पूरयतु। च. वेदवेदाङ्गादीनि गभीराणि शास्त्राणि सन्ति। अत्र रेखाङ्कितपदमस्ति शास्त्राणि। रिक्तस्थानं पूरयतु। चतुर्थः प्रश्नः। अधः प्रदत्तानां पदानाम् उदाहरणानुसारं विभक्तिं वचनं च लिखत। पदं, विभक्तिः, वचनं। यथा अत्र अस्ति मातः, सम्बोधनम्, एकवचनं, तव। तस्य विभक्तिः किं भवति, वचनं किं भवति लिखन्तु। मञ्जूषा, विभक्तिः किं भवति, वचनं किं भवति लिखतु। संस्कृतिः, विभक्तिः किं भवति, वचनं च किं भवति लिखन्तु। जनानां, विभक्तिः किं भवति, वचनं च किं भवति लिखन्तु। जीवनस्य, विभक्तिः किं भवति, वचनं किं भवति लिखन्तु। धरायां, विभक्तिः किं भवति, वचनं किं भवति लिखन्तु। शास्त्रेषु, विभक्तिः किं भवति, वचनं किं भवति लिखन्तु। पञ्चमः प्रश्नः। अधोलिखितानां पद्यांशानां यथायोग्यं मेलनं कुरुत। कवर्गः, अयि मातस्तव पोषणक्षमता। वेदव्यास वाल्मीकिमुनीनां, पौराणिक सामान्यजनानां, श्रुतिसुखनिनदे सकलप्रमोदे, वैद्यव्योम शास्त्रादिविहारा। खवर्गः, स्मृतिहितवरदे सरसविनोदे, विजयते धरायां मम वचनातीता सुन्दर सुरभाषा। कालिदास बाणादिकवीनां, जीवनस्य आशा सुन्दर सुरभाषा। षष्ठः प्रश्नः। उदाहरणानुसारम् अधः प्रदत्तानां पदानाम् एकपदेन अर्थं लिखत। यथा देवस्य आलयः देवालयः। सुराणां भाषा, रिक्तस्थानं पूरयन्तु। सुन्दरी सुरभाषा, रिक्तस्थानं पूरयन्तु। नवरसैः रुचिरा, रिक्तस्थानं पूरयन्तु। अत्र द्वशीति पृष्ठे एका बालिका उपविश्य पठन्ती अस्ति। पोषणस्य क्षमता, रिक्तस्थानं पूरयन्तु। मञ्जुलभाषा, रिक्तस्थानं पूरयन्तु। पृष्ठसङ्ख्या 83। सप्तमः प्रश्नः। पेटिकातः पदानि चित्वा रिक्तस्थानानि पूरयत। पेटिकायाम् अस्ति कालिदासवाणादि, आशा, संस्कृतिः, विजयते, मम, वेदविषय, मञ्जुलमञ्जूषा, सकलप्रमोदे। यथा मुनिवर विकसित कविवर विलसित। अत्र रिक्तस्थाने किं भवति? मञ्जुलमञ्जूषा भवति, सुन्दर सुरभाषा। तथा अत्रपि लेखनीयं। क. अयि मातः तव पोषणक्षमता, रिक्तस्थानं वचनातीता। वेदव्यास वाल्मीकिमुनीनां, रिक्तस्थानं कवीनां। ग. पौराणिक सामान्यजनानां जीवनस्य, रिक्तस्थानं। घ. श्रुतिसुखनिनदे, रिक्तस्थानं श्रुतिहितवरदे सरसविनोदे। ङ्. गतिमतिप्रेरक काव्यविशारदे तव, रिक्तस्थानं एषा सुन्दर सुरभाषा। च. नवरस रुचिरालङ्कृतिधारा, रिक्तस्थानं वेदान्तविचारा। छ. वैद्य व्योम शास्त्रादिविहारा, रिक्तस्थानं धरायां। सुन्दरसुरभाषा। अष्टमः प्रश्नः। अधोलिखितविकल्पेषु प्रसङ्गानुसारम् अर्थं चिनुत। क. मञ्जुलमञ्जूषा इत्यस्य कः अर्थः? चत्वारः विकल्पः अस्ति। कठोरभाषा, शोचनीयभाषा, मनोहररूपेण सङ्कलिता, सामान्यभाषा। ख. सुन्दरसुरभाषा केषां जीवनस्य आशा उच्यते? चत्वारः विकल्पः। केवलं कवीनां, बालकानां, पौराणिकसामान्यजनानां, छात्राणां। ग. सुन्दरसुरभाषा कुत्र विजयते? चत्वारः विकल्पः। आकाशे, जलधौ, धरायां, पवने। घ. सुन्दरसुरभाषायां किं नास्ति? चत्वारः विकल्पः। शास्त्रज्ञानं, संस्कृतिः, वेदान्तचिन्तनम्, अशुद्धिः। ङ्. कविः सुन्दरसुरभाषां केन पदेन सम्बोधयति? पुनः चत्वारः विकल्पः। पितः, मातः, भ्रातः, दातः। पृष्ठसङ्ख्या 84। योग्यताविस्तरः। पृष्ठसङ्ख्या 84। योग्यताविस्तरः। संस्कृतप्रशस्तयः। मातृभूमिः सदा सेव्या, मातृभाषा तथैव च, भारतं मातृभूमिर्नो मातृभाषा हि संस्कृतम्। भारतस्य प्रतिष्ठे द्वे, संस्कृतं संस्कृतिस्तथा, विहाय संस्कृतं नास्ति, संस्कृतिः संस्कृताश्रिता। पुरुषाः संस्कृताः सन्तु, महिलाः सन्तु संस्कृताः, संस्कृतेन विचारेण राष्ट्रं भातु सुसंस्कृतम्। संस्कृतं संस्कृतेर्मूलं ज्ञानविज्ञानवारिधिः, वेदान्ततत्त्वार्थसञ्जुष्टं लोकालोककरं शिवम्। यावत् भारतवर्षं स्यात् तावत् विन्ध्यहिमाचलौ, यावत् गङ्गा च गोदा च तावदेव हि संस्कृतम्। श्लोकस्य दक्षिणभागे एकं चित्रमस्ति। अत्र पर्वतप्रदेशे सूर्योदयवेलायाम् एकः कृषकः हलं नीत्वा तथा च एकः सैनिकः नृत्यं कुर्वन्तौ स्तः। प्रथमं, संस्कृतेन जीवनं कथं समृद्धं भवेत् इति अधिकृत्य सुन्दरसुरभाषा धरायां विजयते इति संस्कृतनाटिकया छात्राः जागरूकाः करणीयाः। द्वितीयं, सरलसंस्कृतगीतानां सङ्ग्रहं कुरुत, कक्षायां च गायत। यथा सुरससुबोधा विश्वमनोज्ञा, मनसा सततं स्मरणीयं, मृदपि च चन्दनमस्मिन् देशे इत्यादीनि। तृतीयं, संस्कृतसाहित्ये प्रसिद्धानां कवीनां काव्यानां च सङ्ग्रहः करणीयः इति सप्तमः पाठः। शृण्वन्तः आसन् अष्टकक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकं। वाचनस्वरः प्रसीदरञ्जनमेहरः, ध्वन्याङ्कनं मञ्जुकुमारी, निर्माणसहयोगः कुसुमलता, निर्देशनं तथा निर्माणं विमलेशचौधरी, एवं च प्रस्तुतिः CIET NCERT Navadehali Bharatam.